ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ विंशोऽध्यायः। श्रीशुक उवाच तयोस्तदद्भुतं कर्म दावाग्निर्मोक्षमात्मनः गोपास्त्रीभ्यः समाचक्युः प्रलम्बवदमेव च गोपवृद्धाश्च गोप्यश्च तदुपाकर्ण्यविस्मिताः मेनिरे देवप्रवरौ कृष्णरामौ व्रजं गतौ ततः प्रावर्तत प्रावृट् सर्वसत्त्वसमुद्भवा विद्योत्तमानपरिधिः विस्फूर्जितनभस्थला सान्द्रनीलाम्बुदैर्व्योम सविद्युत्स्तनयित्नुभिः अस्पष्टज्योतिराच्छन्नं ब्रह्मेव सगुणं बभौ अष्टौ मासान्निपीतं यद् भूम्याश्चोदमयं वसु स्वगोभिर्मोक्तुमारेभे पर्जन्यः कालागते तडिद्वन्तो महामेघाः छन्दश्वसनवेपिताः प्रीणनं जीवनं यस्य मुमुचुः करुणा इव तपकृशादेवमीढा आसीद्वर्षीयसीमहि यतैव काम्यतपसः तनु सम्प्राप्य तत्फलं निशामुकेषु कत्योधाः तमसा भान्ति नग्रहाः यथा पापेन पाखण्डा न हि वेदा कलौ युगे श्रुत्वा पर्जन्यनिनदं मण्डूकाव्यसृजन् गिरः तूष्णीं शयानाः प्राग्यद्वद् ब्राह्मणा नियमाज्ञये आसन् उत्पतवाहिन्यः क्षुद्रनद्यो अनुशुष्यतीः पुंसो यथा स्वतन्त्रस्य देहद्रविणसम्पदः हरिता हरिभिषष्पैः इन्द्रगोपैश्च लोहिताः उच्चिलीन्द्रकृतच्छाया नृणां श्रीर्यिव भूरभूत् क्षेत्राणि सस्यसम्पद्भिः कर्षकाणां मुदं ददुः धनिनाम् उपतापं च दैवाधीनमजानताम् जलस्थलोकसः सर्वे नववारिणि सेवया अबिभ्रद्रुचिरं रूपं यथा हरिनिषेवया सरिद्भिः सङ्गतः सिन्धुः चक्षुभेश्वसनोर्मिमान् अपक्वयोगिनश्चित्तं कामाक्तं गुणयुग्यता गिरयो वर्षधाराभिः हन्यमानान विव्यतुः अभिभूयमाना व्यसनैः यथा दोक्षजचेतसः मार्गा बभूव संदिग्धाः तृणैश्चन्नाह्य संस्कृताः नाभ्यस्यमाना श्रुतयो द्विजेः कालहता इव लोकबन्धुषु मेघेषु विद्युतश्चलसौहृदाः स्थैर्यं न चक्रुर्कामिन्यः पुरुषेषु गुणेष्विव धनुर्वियति माहेन्द्रं निर्गुणं च गुणिन्यभात् व्यक्ते गुणव्यतिकरे अगुणवान् पुरुषो यथा नरराजोडुपश्चन्नः स्वज्योत्स्नाराजितैर्घनैः अहं मत्याभासितया स्वभासा पुरुषो यथा मेघागमोत्सवा हृष्टाः प्रत्यनन्दञ्चिकण्डिनः गृहेषु तप्ता निर्विन्ना यथाच्युतजनागमे पीत्वापः पादपाः पद्भिः आसन्नानात्ममूर्धयः प्राक्षामास्तपसा श्रान्ताः यथा कामानुसेवया सरस्वशान्तरोधस्सु न्यूषुरङ्गापि सारसाः गृहेष्वशान्तकृत्येषु ग्राम्या इव दुराशयाः जलौघैर्निरभिद्यन्त सेतवो वर्षतीश्वरे पाखण्डिनाम सद्वादैः वेदमार्गाः कलौ यथा व्यमुञ्चन् वायुभिर्नुन्ना भूतेभ्यो अतामृतं
गणाः यथाशिशो विष्पतयः काले काले त्रिजेरिताः एवं वनं तद्वर्षिष्टं पक्वगर्जूरजम्बुमते गोपालैर्वृतोरन्तुं सबलः प्राविशद्हरिः देनवो मन्दगामिन्य ऊदो भारेण भूयसा ययुर्भगवताहूता द्रुतं प्रीत्या स्नुतस्तनीः वनौकसः प्रमुदिता वनराजीर्मदुच्युतः जलधारा गिरेर्नादान् आसन्ना ददृशे गुहाः क्वचिद्वनस्पतिक्रोढे गुहायां चाभिवर्षति निर्विश्य भगवान् रेमे गन्धमूलपलाशनः तद्योधनं समानीतं शिलायां सलिलान्तिके सम्भोजनीयैर्बुभुजे गोपैः सङ्कर्षणान्वितः शाद्वलोपरि संविश्य चर्वतो मीलिते क्षणान् तृप्तान् वृषान् वत्सतरान् गाश्च स्वोधोभरश्रमाः प्रावृढश्रियं च तां वीक्ष्य सर्वभूतमुदावहां भगवान् पूजयान् चक्रे आत्मशक्त्युपबृंहितां एवं निवसतोस्तस्मिन् रामकेशवयोर्व्रजे शरत्समभवद्व्यभ्रा स्वच्छाम्भव परुषान्निला शरदा नीरजोत्पत्त्या नीरानि प्रकृतिं ययुः भ्रष्टानाम् इव चेतांसि पुनर्योगनिषेवया व्योम्नोब्धं भूतशाबल्यं भुवः पङ्कमपामलं शरञ्जगाराश्रमिणां कृष्णे भक्तिर्यथा शुभं सर्वस्वं जलदा हित्वा विरेजो शुभ्रवर्चसः यथा त्यक्तैषणाः शान्ताः मुनयो मुक्तकिल्बिषाः गिरयो मुमुचुस्तोयं क्वचिन्न मुमुचुः शिवं यथा ज्ञानामृतं काले ज्ञानिनो दधते न वा नैवाविदन् क्षीयमानं जलं गाधजलेचराः यथायुरन्वहं क्षय्यं नरामूढाः कुटुम्बिनः गाधवारिचरास्तापम् अविन्दन् चरदर्कजं यथा दरिद्रः कृपणः कुटुम्या विजितेन्द्रियः शनैर्शनैर्जहुः पङ्कं स्थलान्यामं च वीरुदः यथाहममतां धीराः शरीरादिष्वनात्मसु निश्चलाम्बुरभूतूष्णीं समुद्रशरदागमे आत्मन्युपरते सम्यक् मुनिर्व्युपरतागमः केदारेभ्यस्त्वपो गृह्णन् कर्षकादृढसेतुभिः यथा प्राणैर्स्रवज्ञानं तन्निरोधेन योगिनः शरधर्कांशुजांस्तापान् भूतानामुडुपोहरत् देहाभिमानजम्बोधो मुकुन्दो व्रजयोषिताम् कम्मशोभत निर्मेघं शरद्विमलतारकं सत्त्वयुक्तं यथा चित्तं शब्दब्रह्मार्थदर्शनम् अखण्डमण्डलो व्योम्नि रराजोटुकनैर्शशी यथा यदुपतिः कृष्णो वृष्णिचक्रावृतो भुवि आश्लिष्य समशीतोष्णं प्रसूनवनमारुतं जनास्तापं जगुर्गोप्यो न कृष्णहृतचेतसः गावो मृगा खगा नार्यः पुष्पिन्यः शरदा भवन् अन्वीयमाना स्ववृषैः फलैरीशक्रिया इव उदहृष्यन् वारिजानि सूर्योत्तानि कुमुद्विना राज्ञा तु निर्भया लोका यथा दस्युन्विना नृप
पुरग्रामेष्वाघ्रयणैः ऐन्द्रियैश्च महोत्सवैः बभूवुः पक्वसस्याट्या कलाभ्यां नितरां हरेः वनिं मुनिनृपस्नाता निर्गम्यार्तान् प्रपेदिरे वर्षरुद्धा यथा सिद्धाः स्वपिण्डान् कालागते। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे प्रावृढशरद्वर्णनं नाम विंशोऽध्यायः। अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ एकविंशोऽध्यायः। श्रीशुक उवाच इत्थं शरत्स्वच्छजलं पद्माकरसुगन्धिना न्यविशद्वायुना वातं स गोपालकोच्युतः कुसुमितवनराजिजुष्मिभृङ्गद्विजकुलगुष्टसर सरिन्महीध्रं मधुपतिरवगाह्य चारयन् गागा सह पशुपालबलश्चुकूजवेणुं तद्व्रजस्त्रिया श्रुत्य वेणुगीतं स्मरोदयं काश्चित् परोक्षं कृष्णस्य स्वसखीभ्योऽन्ववर्णयन् तद्वर्णयितुमारब्धाः स्मरन्त्यः कृष्णचेष्टितं नाशकन् स्मरवेगेन विक्षिप्तमनसो नृप। बर्हापीडं नटवरवपुः कर्णयोः कर्णिकारं बिभ्रद्वासः कनककपिशं वैजयन्तीं च मालां रन्ध्रान् वेणोरधरसुधया पूरयन् गोपवृन्दैः बृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः। इति वेणुरवं राजन् सर्वभूतमनोहरं श्रुत्वा व्रजस्त्रियः सर्वा वर्णयन्त्योभिरेभिरे गोप्यऊचुः अक्षन्वतां फलमिदं न परं विदामः सख्यपशूननु विवेश यतोर्वयस्यैः वक्त्रं व्रजेशसुतयोरनुवेणुजुष्टं यैर्वा निपीतमनुरक्तकटाक्षमोक्षं चूतप्रवालबर्गस्तबकोत्पलाब्जमालानुपृक्त परिधानविचित्रवेषौ मध्ये विरेजतुरलं पशुपालगोष्ठ्यां रङ्गे यथा नटवरौ क्वच गायमानौ गोप्यः किमाचरदयं कुशलं स्म वेणुः दामोदराधरसुधामपि गोपिकानां भुङ्क्ते स्वयं यदवशिष्टरसं हृदिन्यो हृष्यत्वचोश्रुमुमुचुस्तरवो यतार्यागां वृन्दावनं सखिभुवो वितनोति कीर्तिं यद्देवकी सुतपदाम्बुजलब्धलक्ष्मी गोविन्दवेणुमनुमत्तमयूरनृत्यं प्रेक्ष्यादृशान्वपरतान्यसमस्तसत्त्वं धन्यास्ममोडमतयोऽपि हरिण्ययेता यानन्दनन्दनमुपात विचित्रवेषम् आकर्ण्य वेणुरनितं सग कृष्णसारागा पूज्यां तधोर्विरचितां प्रणयावलोकैः कृष्णं निरीक्ष्य वनितोत्स्वरूपशीलं श्रुत्वा च तत्वनितवेणुविचित्रगीतं देव्यो विमानगतय स्मरनुन्नसारागा भ्रश्यत्प्रसूनकभरामुमुहुर्विनिव्यग गावश्च कृष्णमुखनिर्गतवेणुगीत पीयूषमुत्तबितकर्णपुटैर्बिभन्त्यः शावास्नुतस्तनपयः कपलास्म
तस्तुः गोविन्दम् आत्मनिदृशाश्रुकला स्पृशन्त्यग प्रायो बताम्बविहकाः मुनयो वनेऽस्मिन् कृष्णेक्षितं तदुदितं कलवेणुगीतम् आरुह्य ये द्रुमभुजान् रुचिरप्रवालान् शृण्वन्त्यमीलितदृशो विगतान्यवाचग नद्यस्तदा तदुपधार्य मुकुन्दगीतम् आवर्तलक्षितमनोभवभग्नवेगाः आलिङ्गनस्तगितमूर्मिभुजैर्मुरारेः गृह्णन्ति पादयुगलं कमलोपहाराः दृष्ट्वा तपे व्रजपशून् सह रामगोपैः सञ्चारयन्तमनुवेणुमुदीरयन्तं प्रेम प्रवृद्ध उदितकुसुमावलीभिः सख्योर्व्यधात् स्ववपुषाम्बुद आतपत्रं पूर्णाः पुलिन्द्य उरुगाय पदाब्जराग श्रीकुङ्कुमेन दयितास्तनमण्डितेन तद्दर्शनस्मररुजस्तृणरूषितेन लिम्पन्त्याननकुचेषु जगुस्तधादिं हन्तायमद्रिरबला हरिदासवर्यो यद्रामकृष्णचरणस्पर्शप्रमोदः मानं तनोति सगगोघनयोस्तयोर्यत् पानीयसूयवसकन्धरकन्दमूलैः गोपकैरनुवनं नयतोरुदार वेणुस्वनैः कलपदैस्तनुभृत्सु सख्यः अस्पन्दनं गतिमतां पुलकस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विदा भगवतो या बृन्दावनचारिणः वर्णयन्त्यो मितो गोप्यः क्रीडास्तन्मयतां ययुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वेणुगीतं नाम एकविंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।